भूमिर्भूम्नाद्यौर्वरिणान्तरिक्षम् महित्वा उपस्थे देव्यदितेऽग्निमन्नादमन्नाद्यायादधे आयङ्गौः पृश्निरक्रमीदसनन्मातरम् पुनः पितरम् च प्रयन्त्सुवः। त्रिगुंशद्धाम विराजति वाक्पतङ्गाय शिश्रिये प्रत्यस्य वहद्युभिः अस्य प्राणादपानत्यन्तश्चरति रोचना व्यख्यन्महिषः सुवः। यत्त्वा क्रुद्धः परोवपमन्युना यदवर्त्या सुकल्पमग्ने तत्तव पुनस्त्वोद्दीपयामसि। यत्ते मन्युपरोप्तस्य पृथिवीमनुदध्वसे आदित्या विश्वे तद्देवावसवश्च समाभरन्। मनोज्योतिर्जुषतामाज्यं विच्छिन्नं यज्ञगुं समिमन्दधातु। बृहस्पतिस्तनुतामिमन्नो विश्वे देवा इह मादयन्ताम्। सप्तते अग्ने समिधः सप्त जिह्वाः सप्त ऋषयः सप्त धाम प्रियाणि सप्त होत्राः सप्त धात्वा यजन्ति सप्त योनीरापृणस्वाघृतेन। पुनरूर्जा निवर्तस्व पुनरग्न इषायुषा पुनर्नः पाहि विश्वतः। सह रय्या निवर्तस्वाग्ने पिन्वस्वधारया विश्वप्स्रिया विश्वतस्परी। लेकः सलेकः सुलेकस्तेन आदित्या आज्यञ्जुषाणा वियन्तु केतः सकेतः सुकेतस्तेन आदित्या आज्यञ्जुषाणा वियन्तु विवस्वागुम् अदितिर्देवज्योतिस्तेन आदित्या आज्यञ्जुषाणा वियन्तु। मेदिनी देवी वसुन्धरा स्याद्वसुधा देवी वासवी। ब्रह्मवर्चसः पितॄणां श्रोत्रं चक्षुर्मनः। देवी हिरण्यगर्भिणी देवी प्रसूवरी। रसने सत्यायने सीदा। समुद्रवती सावित्री हनो देवी मह्यकी। महाधरणी महोर्यतिस्था। शृङ्गे शृङ्गे यज्ञे यज्ञे विभीषणी। इन्द्रपत्नी व्याजनी सुरसित इह। वायुपरी जलशयनी स्वयं धारा सत्यन्धोपरि मेदिनी। सोपरिधत्तङ्गाय विष्णुपत्नीं महीं देवीं माधवीं माधवप्रियाम् लक्ष्मीं प्रियसखीं देवीं नमाम्यच्युतवल्लभाम्।